शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च
मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः
सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा
शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः, शंकराय च मयस्कराय च नमः, शिवाय च शिवतराय च ईशानः, सर्वविद्यानामीश्वरः, सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः, शंकराय च मयस्कराय च नमः, शिवाय च शिवतराय च ईशानः, सर्वविद्यानामीश्वरः, सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः, शंकराय च मयस्कराय च नमः, शिवाय च शिवतराय च ईशानः, सर्वविद्यानामीश्वरः, सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः, शंकराय च मयस्कराय च नमः, शिवाय च शिवतराय च ईशानः, सर्वविद्यानामीश्वरः, सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः, शंकराय च मयस्कराय च नमः, शिवाय च शिवतराय च ईशानः, सर्वविद्यानामीश्वरः, सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः, शंकराय च मयस्कराय च नमः, शिवाय च शिवतराय च ईशानः, सर्वविद्यानामीश्वरः, सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः, शंकराय च मयस्कराय च नमः, शिवाय च शिवतराय च ईशानः, सर्वविद्यानामीश्वरः, सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः, शंकराय च मयस्कराय च नमः, शिवाय च शिवतराय च ईशानः, सर्वविद्यानामीश्वरः, सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः, शंकराय च मयस्कराय च नमः, शिवाय च शिवतराय च ईशानः, सर्वविद्यानामीश्वरः, सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो।
शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च
शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां
ब्रह्माधिपति महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपति महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपति महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपति महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपति महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपति महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपति महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपति महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपति महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपति महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो।
शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च
मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः
सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां
ब्रह्माधिपति महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः। शंकराय च मयस्कराय च नमः। शिवाय च शिवतराय च ईशानः। सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपति महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः। शंकराय च मयस्कराय च नमः। शिवाय च शिवतराय च ईशानः। सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपति महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः। शंकराय च मयस्कराय च नमः। शिवाय च शिवतराय च ईशानः। सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपति महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः। शंकराय च मयस्कराय च नमः। शिवाय च शिवतराय च ईशानः। सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपति महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः। शंकराय च मयस्कराय च नमः। शिवाय च शिवतराय च ईशानः। सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपति महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः। शंकराय च मयस्कराय च नमः। शिवाय च शिवतराय च ईशानः। सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपति महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः। शंकराय च मयस्कराय च नमः। शिवाय च शिवतराय च ईशानः। सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपति महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः। शंकराय च मयस्कराय च नमः। शिवाय च शिवतराय च ईशानः। सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपति महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयोभवाय च नमः। शंकराय च मयस्कराय च नमः। शिवाय च शिवतराय च ईशानः। सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपति महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो।
शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। शंभवाय च मयूभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते महिर्ब्रह्मणुधपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो।